अथ श्री रघुत्तम तीर्थ स्तोत्रम्। रघुत्तम गुरुं वंदे सर्वाभीष्ट प्रदायकम्। कामधेनु समं दाने कल्पवृक्ष समं भुवि। सर्वसंपत्प्रदं नृणां सर्वारिष्ट निवारकम्। संतान संपद्दातारं रघुत्तम गुरुं भजे। रघुत्तमाय पूज्याय सर्वाभीष्ट प्रदायिने। रामभक्ताय शांताय निर्मलाय नमो नमः। रघुत्तमाय दान्ताय सदात्यंत दयालवे। ज्ञानभक्त्यादिपूर्णाय गुरुवर्याय ते नमः। नमतां कामधेनुं च भजतां च सुरद्रुमं। सेवकानां च भक्तानां चिंतामणिमुपास्महे। रघुत्तमाय शुद्धाय जितेन्द्रियवराय च चिन्तिताभीष्टदात्रे च ज्ञानिवर्याय ते नमः। रघुनाथार्य भक्ताय तपोध्यानपराय च कलावभीष्टदानार्थं ह्यवतीर्णाय ते नमः। मूकोऽपि यत्प्रसादेन वाग्मी भवति सर्वदा। अंधोपि दिव्यचक्षुष्मान् सेवया च गुरोर्मुहुः। भूतप्रेतपिशाचादिपीडायस्य प्रसादतः न भवेत् सर्वपापघ्नं रघुत्तममुपास्महे। वन्ध्यापि यत्प्रसादेन पुत्रवत्यचिराद् भवेत्। सुपाद् भवति पंगुश्च तं भजेऽहं रघुत्तमम्। यः पूर्वं हि मृतं बालमुदकप्रोक्षणेन च अजीवयच्च ध्यानेन सेवेऽहं तं रघुत्तमम्। तत्त्वप्रकाशिकाव्याख्यां भावबोधाख्यटिप्पणीं कृतवन्तं मुनिवरं रघुवर्यमुपास्महे। पुत्रपौत्रप्रदातारं दारिद्र्यतिमिरापहं संसारतारणेनावं सेवे तं गुरुभास्करम्। सर्वशास्त्रप्रवक्तारं शिष्येभ्यः प्रीतये हरेः। रामपादाब्जभृङ्गं च भजे भाग्यनिधिं गुरुं। विष्णुपादोद्भवा गङ्गा यथा पापं चिरार्जितं विनाशयति तद्वच्च गुरुपादोदकं शुभम्। यद्वृन्दावनदर्शनेन च सदा सौभाग्यभाग्यादयः। भक्तिज्ञानशमादिसद्गुणगणाः कैवल्यसन्दायकाः। जायन्ते भुवि केवलं च महतो वैराग्यवाराम्निधेः। सौशील्यादिगुणाकरस्य च पुनः किं सेवया सद्गुरोः। श्रीमूलरामं च तथैव वंशं सीतापतिं दिग्विजयं च रामम्। श्रीव्यासमुष्टिः परिपूजयन्तं रघुत्तमं शान्तनिधिं स्तुवेऽहम्। रोट्टी वेङ्कटभट्टार्यवंशजेनाल्पमेधसा। माधवेन कृतं स्तोत्रं भूयात् प्रीत्यै रमापतेः। इति श्रीरोट्टिवेङ्कटभट्टार्यवंशजेन श्रीमाधवाचार्येण कृतं श्रीरघुत्तमतीर्थस्तोत्रम्।